हे स्वामिनाथ करुणाकरदीनबन्धो श्रीपार्वतीशमुखपङ्कजपद्मबन्धो श्रीशादिदेवगणपूजितपादपद्मा वल्लीशनाथ मम देहि करावलम्बम् देवादिदेवसुत देवगणादिनाथ देवा देवेन्द्र सुगीतकीर्ते वल्लीशनाथ मम देहि करावलम्भम् नित्यान्नदाननिरताखिलरोगहारिन् तस्मात् प्रधानपरिपूरितभक्तकामा श्रुत्यागमप्रणववाच्य निजस्वरूप वल्लीशनाथ मम देहि करावलम्भम् क्रौञ्चा पाशादिशस्त्रपरिमण्डित देव्यपाने श्रीकुण्डलीशधरतुण्ड शिखेन्द्रवाहा वल्लीशनाथ मम देहि करावलम्भ देवादिदेवरथमण्डलमध्य देवेन्द्रपीठनगरं शूरं निहत्य सुरकोटिभिरीड्यमाना वल्लीशनाथ मम देहि करावलम्बम् हीरादिरत्नमनियुक्तकिरीटहारा केयूरकुण्डलसत्कवचाभिरामं हे के वीरतारक जयामरबृन्दवन्द्या वल्लीशनाथ मम देहि करावलम्बम् पञ्चाक्षरादिमनुमन्त्रितगाङ्गतोयै पञ्चामृतै प्रमुदितेन्द्र मुखैर्मुनेन्द्रै पट्टाभिषिक्त हरियुक्तपरासनाथ वल्लीशनाथ मम देहि करावलम्बं श्रीकार्तिकेयकरुणामृतपूर्णदृष्ट्या कामादिरोगकलुषीकृतदुष्टचेत्थं सिक्त्वा तु मामवकलाधर कान्ति कान्त्या वल्लीशनाथ मम देहि करावलम्भम् सुब्रह्मण्याष्टकं पुण्यं ये पठन्ति द्विजोत्तमाः ते सर्वे मुक्तिमायन्ति सुब्रह्मण्यप्रसादतः सुब्रह्मण्याष्टकमिदं प्रातरुत्थाय यः पठेत् कोटिजन्मकृतं पापं तत्क्षणा देवनशती